शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दु शङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवारीशं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामळम्। वामे भूमिसुता पुरस्तु हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वाय्वादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामळम्। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। वाल्मीकिगिरिसम्भूता रामाम्भोनिधिसङ्गता श्रीमद् रामायणी गङ्गा पुनाति भुवनत्रयम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्।
जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ श्रीमद्वाल्मीकीय रामायणे बालकाण्डे 28 सर्गः। प्रतिगृह्य ततोऽस्त्राणि प्रहृष्टवदनः शुचिः गच्छन्नेव च काकुत्स्थो विश्वामित्रमथाब्रवीत् गृहीतास्त्रोऽस्मि भगवन् दुराधर्षः सुरैरपि अस्त्राणां त्वहमिच्छामि संहारान् मुनिपुङ्गव। एवं ब्रुवति काकुत्स्थे विश्वामित्रो महातपाः संहारान् व्याजहाराथ धृतिमान् सुव्रतः शुचिः। सत्यवन्तं सत्यकीर्तिं धृष्टं रभसमेव च प्रतिहारतरं नाम पराङ्मुखमवाङ्मुखम्। लक्ष्यालक्ष्यविमौ चैव दृढनाभसुनाभकौ दशाक्षशतवक्त्रौ च दशशीर्षशतोदरौ पद्मनाभमहानाभौ दुन्दुनाभस्वनाभकौ ज्योतिषं शकुनं चैव नैरास्यविमलावुभौ यौ गन्धर्वविनिद्रौ च दैत्यप्रमथनौ तथा शुचिबाहुर्महाबाहुः निष्कळिर्विरुचस्तथा सार्चिमाली धृतिमाली वृत्तिमान् रुचिरस्तथा पित्र्यः सौमनसश्चैव विधूतमकरावुभौ परवीरं रतिं चैव धनधान्यौ च राघव कामरूपं कामरुचिं मोहमावरणं तथा जृम्भकं सर्पनाथं च पन्थानवरुणौ तथा कृशाश्वतनयान् राम भास्वरान् कामरूपिणः प्रतीच्छ मम भद्रं ते पात्रभूतोऽसि राघव। बाढमित्येव काकुत्स्थः प्रहृष्टेनान्तरात्मना दिव्यभास्वरदेहाश्च मूर्तिमन्तः सुखप्रदाः केचिदङ्गारसदृशाः केचिद्धूमोपमास्तथा चन्द्रार्कसदृशा केचित् प्रह्वाञ्जलिपुटास्तथा रामं प्राञ्जलयो भूत्वा ब्रुवन् मधुरभाषिणः इमे स्म नरशार्दूल शाधिकिं करवामते गाम्यतामिति तानाह यथेष्टं रघुनन्दनः मानसा कार्यकालेषु साहाय्यं मे करिष्यथ। अथ ते राममामन्त्र्य कृत्वा चापि प्रदक्षिणम् एवमस्त्विति काकुत्स्थमुक्त्वा जग्मुर्यथागतम् स च तान् राघवो ज्ञात्वा विश्वामित्रं महामुनिं गच्छन्नेवाथ मधुरं श्लक्ष्णं वचनमब्रवीत् किमेतन्मेघसङ्काशं पर्वतस्याविदूरतः वृक्षखण्डमितो भाति परं कौतूहलं हि मे दर्शनीयं मृगाकीर्णं मनोहरमतीव च नानाप्रकारैः शकुनैः वल्गुभाषैरलङ्कृतं निःसृता स्मो मुनिश्रेष्ठ
कान्ताराद्रोमहर्षणात् अनया त्ववगच्छामि देशस्य सुखवत्तया सर्वं मे शंस भगवन् कस्याश्रमपदं त्विदं सम्प्राप्ता यत्र ते पाप ब्रह्मघ्ना दुष्टचारिणः तव यज्ञस्य विघ्नाय दुरात्मानो महामुने भगवंस्तस्य को देशः सा यत्र तव याज्ञिकी रक्षितव्या क्रिया ब्रह्मन् मया वध्याश्च राक्षसाः एतत्सर्वं मुनिश्रेष्ठ श्रोतुमिच्छाम्यहं प्रभो। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 28 सर्गः। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। स्वस्ति प्रजाभ्य परिपालयन्तां न्याय्येन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सधना सन्तु जीवन्तु शरदां शतम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम्। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम्। यन्मङ्गलं सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन् मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋषयः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्तत्। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय।